साधुकृत् वृन्दे वृन्दावनेथ मनोहरे पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधर सखो देव श्रीमन् विचेरितद्धारयन् गवलमुरळीवेत्रं नेत्राभिरामतनुद्युतिः विहित जगदीरक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभौ सम्पत्सम्पूरितं तरुवल्लरी सलिलधरणी गोत्र क्षेत्रादिकं कमलापते विलसदुलभे कान्दारान्ते समीरणशीतळे विपुल यमुना तीरे गोवर्धनाचलमूर्धसु ललित मुरलीनादः सञ्जारयन् खलु वात्सकम् क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षथाः रभस विचलत्पुच्छं विच्चायतोऽस्य विलोकयन् किमपि वलिदस्कन्धं रन्ध्रप्रदीक्षमुदीक्षितम् तमथ चरणे बिभ्रत् विभ्रामयन् मुहुरुच्चकैः कुहचन महावृक्षे चिक्षेपित क्षतजीवितम् निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणम् निपतनजवक्षुण्ण क्षोणीरुह क्षतकानने दिवि परिमिळत् वृन्दा वृन्दारका कुसुमोत्करैः शिरसि भवदो हर्षाद् वर्षन्ति नाम तदा हरे सुरभिलतमामूर्धन्यूर्ध्वं कुतकुसुमावली निपतति तवेत्युक्तो बालैः सहेलमुदैरयः झटिति तनुजक्षेपेणार्ध्वं गतस्तरुमण्डलात् कुसुमनिकरः सोऽयं नूनं समेधि शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषादपे तपनतनया पादः पातुं गता भवदादयः चलितगरुदं प्रेक्षामासुर्बकं खलु विस्मृतम् क्षितिधरगरुच्चेदे कैलासशैलमिवापरम् पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः स किल निगिलन्नग्निप्रख्यं पुनर्द्रुतमुद्वमन् दलयितुमगात्रूट्या कोट्या तदा शुभवान् विभो खलजनभिदा जुञ्जुश्चञ्जुः प्रगृह्य ददारतम् सपदि सहजां सन्द्रष्टुं वामृतां खलु पूतनाम् अनुजमखमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं यादे तस्मिन् बके सुमनोगणे किरति सुमनो वृन्दं वृन्दावनात् गृहमय्यथाः ललितमुरलीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्यारात् आरूढमोदमुदीक्षितः जनितजननी नन्दानन्दः समीरणमन्दिर प्रतिदवसदे शौर्ये दूरीकुरुष्व ममामयान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।